वनानिगमनं हत्वामृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं वालीनिग्रहणं समुद्रतरणं लङ्काभुजीदाहनं पश्चात् रावणकुम्भकर्णनिधनम् एतद्धि रामायणम्। रामायणस्य विषये वयं सर्वं जानीमः। बहवः युगाः अभवन्। त्रेत द्वापर कलियुगं कृत्वा रामायणं तिष्ठति। तदर्थं रामायणस्य विषये अथवा तत्र धर्मविग्रहवान् रामस्य विषये वा पठनस्य आवश्यकता तु नास्ति। संस्कृतभारती रामायणाचरणं कर्तुं विशेषं कारणमस्ति। भाषा प्रथमं तु भाषते, तदनन्तरं लिपि भवति, तदनन्तरमेव व्याकरणं भवति। प्रथमं व्याकरणं लिपि भाषा एव न भवति। प्रथमं जनाः वदन्ति, अनन्तरं ये विदुषः सन्ति ते तन्निमित्तं लिपेः पुनः व्याकरणस्य इत्यादि निर्माणं। यदा अस्माकं राष्ट्रं भारतराष्ट्रं राष्ट्ररूपेण परिणितं, राष्ट्रं तु प्रथमं तु न आसीत्। राष्ट्रस्य निर्माणं यदा भवति तन्निमित्तम् एक संस्कृति अपेक्षितमस्ति। एकस्मिन् भूमौ ये निवसन्ति तादृशजनानां मध्ये वयम् एकम् इति बोधं यदा जनयति तदा एकराष्ट्ररूपेण परिणमति। तन्निमित्तं संस्कृतेः प्रचारः अपेक्षितः अस्ति। अस्माकं पूर्वजाः ये महर्षिणः सन्ति ते सम्पूर्णराष्ट्रे जागरणं कृतवन्तः। चतुर्विधपुरुषार्थानां, चतुर्विध आश्रमाणां, तथा च सत्यं वद धर्मं चर इत्यादि मूल्यानां तत् सम्पूर्णराष्ट्रे तस्य प्रचारः कृतः। तन्निमित्तं महर्षिणः तपं कृतवन्तः। तपमित्युक्ते एकत्र उपविश्य मालाजपः नास्ति। सम्पूर्णराष्ट्रे प्रवासं कृत्वा जनजागरणं कृतं। तेनैव एषा भूमिः अत्रत्याः जनाः एकराष्ट्ररूपेण परिणितम्। तदर्थम् एषा संस्कृतिः आर्षसंस्कृतिः इति अपि वदति। यदा ऋषिभिः प्रोक्तं तदर्थम् आर्षसंस्कृतिः। एवम् एतत् राष्ट्रस्य निर्माणार्थं ये महर्षिणः यया भाषया समाजे जागरणं कृतमासीत्, तदा यदा उक्तवान् तदा लिपिः नासीत्, व्याकरणं नासीत्, केवलं व्यवहरन्ति स्म। अस्माकं देशे सम्पूर्णभूमौ, केवलं भारतस्य विषये न, भूमौ एव प्रथमं साहित्यमस्ति ऋग्वेदः। ऋग्वेदं वा यजुर्वेदं वा सामवेदं वा अथर्ववेदं वा तत्र लिखितं न आसीत्, श्रुति आसीत्। ये मन्त्रद्रष्टारः ऋषयः ते यद् दृष्टं तद् शिष्यान् ते उक्तवन्तः। तद् श्रुत्वा तदेव कण्ठस्थीकृत्य श्रुतिपरम्परया वेदं चलति स्म। तदा लिपिः न आसीत्, व्याकरणमपि न आसीत्।
तदेव श्रुति अनन्तरं तस्याः या व्यवहारे आसीत् तस्याः पुनः लिपि अभवत्, पुनः व्याकरणम् अभवत् एवं परिष्कृतम् इति अर्थे संस्कृतम् इति भाषायाः नाम अभवत्। तस्मात् पूर्वं संस्कृतम् इति नाम न आसीत्। संस्कृतम् अनेनैव अस्माभिः ज्ञातव्यं किञ्चित् परिष्कृतमस्ति इति। तदर्थम् अस्माकं व्याकरणे अपि वैदिकं व्याकरणं लौकिकं व्याकरणम् इति पृथक् अस्ति। यद् व्याकरणस्य परिष्करणं जातं, लिपि जाता, व्याकरणं जातम्, एवं यदा संस्कृतम् अभवत् तदा एव लेखनम् आरब्धम्। प्रथमं यत् लिखितं तदस्ति रामायणं। वाल्मीकिरामायणमेव प्रथमं लिखितं साहित्यं सम्पूर्णविश्वे, न तु भारते। तद् येन लिखितं सः अस्ति वाल्मीकिः। तो वाल्मीकिः आदिकविः, रामायणम् आद्यकाव्यम्। यद् संस्कृतभारती इति यत् सङ्घटनमस्ति, 2000 वर्षात् पूर्वं भारते संस्कृतं विहाय अन्य किमपि साहित्यं न आसीत्। संस्कृतं विहाय इदानीं भारते अस्माकं संविधाने 22 भाषाः सन्ति। तेषु प्राचीनतमभाषा अस्ति तमिळ् भाषा। संस्कृतं पाली प्राकृतस्य विषयः न वदन्नस्मि। ये आधुनिकभाषासु 22 भाषासु प्राचीनतमा भाषा अस्ति तमिळ् भाषा। तस्मात् पूर्वं यत्किञ्चित् साहित्यमस्ति तद् सर्वं संस्कृते अस्ति। पृथक् पृथक् नाम उल्लेखनस्य आवश्यकता नास्ति। तस्मात् पूर्वं 2000 वर्षात् पूर्वं किमपि साहित्यं कयापि भाषया भवन्तः द्रष्टुं न शक्नुवन्ति सम्पूर्णे विश्वे। तो तादृशं प्रथमं यत् भारतस्य या भाषा अस्ति, परिष्कृतसंस्कृतभाषा अस्ति, सा भाषा अस्माकं देशे लुप्ता जाता। वैदेशिकशासनेन अत्र आङ्ग्लभाषा सर्वत्र प्रचलति। केवलं ईस्ट् इण्डिया कम्पनी, ब्रिटन् द्वयोपि मिलित्वा सार्धैकशतम् इति 190 वर्षाणि ते शासनं कृतवन्तः भारते। किन्तु इदानीम् अपि अस्माकं देशे आङ्ग्लभाषा माध्यमभाषा अस्ति। विद्याभ्यासस्य शिक्षायाः माध्यमभाषा अस्ति। अस्माकं पार्लिमेण्ट् मध्ये सर्वत्र आङ्ग्लभाषा एव प्रचलति। वयमपि अस्माकम् अपत्यानि अत्र आङ्ग्लमीडियमाध्यमेन पाठयितुम् इच्छामः। किमर्थम्? आङ्ग्लमाध्यमेन एव इदानीम् उदरपूरणं भवितुमर्हति। सर्वेषाम् इच्छा अस्ति किमपि उद्योगं भवेत्। अस्माकं विद्याभारती विद्यालये विशेषेण अन्येपि प्राचीनविद्यालयस्य उपरि लिखति सा विद्या या विमुक्तये। अस्माकं जीवने मुक्तिं दापयति तद् अस्ति विद्या इति। किन्तु वर्तमाने कस्यापि मोक्षेच्छा नास्ति। मुक्ति न आवश्यकम् अस्माकं। कः इच्छति मुक्ति? यदि कोऽपि मुक्ति इच्छति चेत् सः सन्यासी भवति। न तु कोऽपि मुक्तिं न इच्छन्ति। सर्वे किम् इच्छन्ति? नियुक्तिम् इच्छन्ति। सा विद्या या नियुक्तये। नियुक्तिनिमित्तं संस्कृतभाषायाः प्रयोजनं नास्ति। तदर्थं संस्कृतं न पठन्ति। तस्मात् पूर्वम् अस्माकं देशे 500 वर्षाणि यवनशासनमासीत्। तदर्थं महाविद्यालयेषु अरबी डिपार्ट्मेण्ट् अस्ति। उर्दू पाठयति। उर्दू समाचारपत्रमस्ति। गौहट्यामपि अस्ति। प्रातः सर्वे नेत्रं निमीलयन्ति, तदा उर्दू पत्रम् आगच्छति, आङ्ग्लपत्रम् आगच्छति। संस्कृतं नास्ति। भारतस्य स्वाभिमानस्य राष्ट्रस्य या भाषा संस्कृतमस्ति तस्य कुत्रापि दर्शनं नास्ति। भारतीयाः संस्कृतं त्यक्तवन्तः। आङ्ग्लस्य अरबीभाषायाः अरबी पठति चेदपि कुत्रापि नियुक्तिः भवति। नियुक्तिः आवश्यकं, मुक्तिः न आवश्यकं। तदर्थं संस्कृतभारत्याः विशेषरूपेण इदानीं
निर्माणं जातमस्ति, अन्यथा भारते किमर्थम्? इदानीं या भाषा भारतस्य आत्मा अस्ति सा भाषा भारतीयाः त्यक्ता पुनः समाजे जागरणं कृत्वा संस्कृतभाषा पुनः व्यवहारे आनेतुम् एव संस्कृतभारत्याः रूपीकरणं जातमस्ति। तदर्थं संस्कृतभाषा पुनः व्यवहारे आनेतुम् अस्माकं प्रवृत्तिः अस्ति। संस्कृतभारत्याः यत्किञ्चित् प्रथमं साहित्यम् आसीत् तत् संस्कृते वाल्मीकिना लिखितम् अस्ति इति कारणात् वाल्मीकेः जयन्ती वयं संस्कृतभारती आचरामः। प्रत्येकस्य भारतीयस्य दायित्वमस्ति, न तु संस्कृतभारत्याः केनापि अग्रेसरेण भवितव्यम् इति कारणात् संस्कृतभारती करोति। प्रत्येकस्य भारतीयस्य कर्तव्यमस्ति। अद्यतन कार्यक्रमस्य अस्माकं प्रान्तीयसम्मेलनं भाषा बोधनवर्गः इत्यादि विषये अधिकं चिन्तनीयमिति अस्ति इति कारणात् अन्य किमपि न वदामि। बहु दीर्घं वक्तव्यमस्ति रामायणस्य विषये, कवेः विषये, किन्तु अद्य एतावदेव पर्याप्तमिति मन्ये। अहं विरमामि। सर्वेभ्यः नमस्कारः।